స్టార్ట్ చేయమ్మా ధ్రువ్. అందరికీ నమస్కారం. నా పేరు ధ్రువ్. నేను 2వ తరగతి చదువుతున్నాను. మా అమ్మగారి పేరు సౌజన్యదేవి. మా నాన్నగారి పేరు శ్రీనివాస్ కుమార్. మా భగ్ మా భగవద్గీత టీచర్ పేరు సుధా భగవద్గీత మ్యామ్. ఓకే, స్టార్ట్ చేయి. నేను నేను అష్టమోధ్యాయः నేను చాప్టర్ 8 చెప్తున్నాను. చెప్పు. ఓం ఓం శ్రీకృష్ణాయ పరమాత్మనే నమః. శ్రీమద్భగవద్గీత అథాష్టమోధ్యాయः అక్షర పరబ్రహ్మ యోగः. अर्जुन उवाच किं तद्ब्रह्म किमध्यात्मं किं कर्म पुरुषोत्तम अधिभूतं च किं प्रोक्तम् अधिदैवं किमुच्यते अयज्ञः कथं कोत्र देहेऽस्मिन् मधुसूदन प्रयाणकाले च कथं नेयोऽस्मि यथात्मभिः श्रीभगवानुवाच अक्षरं ब्रह्म परमं स्वभावोऽध्यात्म उच्यते यं भूतभावोद्भवकरः विसर्गः कर्म संगतः अतिभूतं क्षरो भावः पुरुषस्यातिदेवतम् अधियज्ञोऽहमेवात्र देहेर्देहभृतां वरा अन्तकाले च मामेव स्मरन् मुक्त्वा कलेवरं तं त्वमेवैति यः प्रयाति त्यजन्ति यः प्रयाति समद्भावम् याति नास्त्यत्र संशयः रम्यमापि स्मरन् भावं चिच्यन्ते कलेवरं तं तमेव इति कौन्तेय स्मदा सदा तद्भावभावतः तस्मात् सर्वेषु कालेषु मां न स्मर्युच्य च मय्यर्पितमनो बुद्धिः मामेव वैश्यस्य संशयः. अभ्यासयोगयुक्तेन चेतसा नान्यगामिना परमं पुरुषं दिव्यं यादि पार्थ न चिन्तयन् कविं पुराणमनसा श्रुतारं मनोरणीयां समनुस्मरेत् यः सर्वस्य दातारमचिन्त्य रूपम् आदित्यवर्णं तमसः परस्तात् प्रयाणकाले मनसा अचलेन भक्त्या योगबलेन चैव भ्रुवोर्मध्ये प्राणमावेश्य सम्यक् सतं परं पुरुषम् उपैति दिव्यम् यदक्षरं वेदविदो वदन्ति विशन्ति यद्यतयो वीतरागाः यदिच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं संग्रहेण प्रवक्ष्ये सर्वद्वाराणि संयम्य मनोहृदि निरुज्य च भूतनायात्मनः प्राणं नास्त्वितो योगधारणाम् ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयाति चिन्तेऽहं स याति परमां गतिम् अनन्यचेता सततं यो मां स्मरति नित्यशः तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः. 15 मामुपेचेत कौन्तेय पुनर्जन्म न विद्यते. మళ్ళీ చెప్పు ధ్రువ్, మళ్ళీ చెప్పు. మాముపేత్య మాముపేత్య పునర్జన్మ కాలయ దుఃఖాలయం శాశ్వత. శాశ్వతం నాప్నువంతి మహాత్మానః సంసిద్ధిం పరమాం గతాః ఆబ్రహ్మభూనా లోకాః పునరావర్తినో అర్జున. मामुपेत्य कौन्तेय पुनर्जन्म न विद्यते सहस्रयुगपर्यन्तम् अहर्यब्रह्मणो विदुः राज्यं योगसहस्रान्तं देहोरात्रयतो जनाः.
18. ఉమ్. अव्यक्ताव्यक्तयः सर्वाः प्रपञ्चहरागमे राज्यागमे प्रलीयन्ते तत्रैवाव्यक्तसंज्ञके రాజ్యాగమేవ శః పార్థ. राज्यागमेव సారీ च సారీ. చెప్పు చెప్పు. అంతేలే. प्रलीयन्ते ఉమ్. प्रलीयन्ते మళ్ళీ చెప్పు. अव्यक्ता అంతే అదే. अव्यक्ताव्यक्तयः सर्वाः प्रपञ्चहरागमे राज्यागमे प्रलीयन्ते तत्रैवाव्यक्तसंज्ञके ఉమ్. भूतग्रामस्य एवायं भूत्वा भूत्वा प्रलीयते राज्यागमे राज्यागमे वशः प्रपञ्चहरागमे परस्तस्मात् भावोऽन्यः अव्यक्तो व्यक्तः सनातनः यस्य सर्वेषु भूतेषु नश्यत्सु न विनश्यति अव्यक्तोऽक्षर इत्युक्तः तमाहुः परमां गतिं यं प्राप्य न निवर्तन्ते तद्धाम परमं मम पुरुषस्य परः पार्थ भक्त्यालभ्यस्वनन्यया यस्यान्तस्थानि भूतानि येन सर्वमिदं ततम् इत्र काले आवृत्तिं च वियोगिनः प्रयाता यान्ति तं कालं वक्ष्यामि भरतर्षभ अग्निर्ज्योतिरः शुक्लः षण्मासा उत्तरायणम् षण्मासा दक्षिणायनम् ఉత్తరాయణమేనమ్మా. षण्मासा उत्तरायणम् तत्र चान्द्रमासं प्रयाता यान्ति तं कालम् 24 మళ్ళీ చెప్పు. అగ్నిర్జ్యోతిరః శుక్లః మళ్ళీ చెప్పు. अग्निर्ज्योतिरः शुक्लः षण्मासा उत्तरायणम् ఉమ్. तत्र प्रयाता गच्छन्ति ब्रह्मविदो जनाः ఉమ్. धूमो राजस्तथा कृष्णः षण्मासा दक्षिणायनम् ఉమ్. तत्र चान्दमसं ज्योतिः योगी प्राप्य निवर्तते ఉమ్. शुक्लकृष्णे कथयिष्यते जगतः शाश्वते मते एकया याचनावृत्तिम् अन्यया वर्तते पुनः ఉమ్. नैते श्रुतिपात जानन् योगे मुह्यते कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन वेदेषु यज्ञेषु तपस्सु चैव ज्ञानेषु यत् पुण्यफलं प्रदिष्टम् अच्येति तत्सर्वमिदं विदित्वा योगी परं स्थानमुपैति चार्यम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अक्षरपरब्रह्मयोगो नाम अष्टमोऽध्यायः ఉమ్. కొంచెం తడబడ్డావు లేదురు మధ్యలో. ఇది 28 శ్లోకంలో అది సెకండ్ లైన్ మళ్ళీ చెప్పు. మళ్ళీ వేదేశగ్నిష్ మళ్ళీ చెప్పు. 28 శ్లోకం. वेदेषु यज्ञेषु तपस्सु चैव ज्ञानेषु यत् దానేషు. पुण्यफलं దానేషు అది. दानेषु यत् पुण्यफलं प्रदिष्टम् అదొక్కటి కరెక్షను. మధ్యలో తడబడ్డావులే కానీ కొంచెం పర్వాలేదు. ఇంకొంచెం మంచిగా నేర్చుకో చాలు. ఓకేనా? ఓకే. ఓకే మ్యామ్.